गजाननमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे भागीशाद्यात् सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्याश्वस्तन्नमामि गजाननं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ఇది షేర్ అయిందా మీకు? అయింది మహోదయ, అయింది. చూడండి, అదే వర్డ్స్, అదే వర్డ్ డాక్యుమెంట్ కనపడుతుందా సార్? కొద్దిగా జూమ్ చేయగలరా సార్? వస్తున్నా ఒక్కసారి. ఇంకొంచెం జూమ్ చేయమంటారా? ఇది ఇంకా కొంచెం చేయండి సార్. మేడం సార్, మీరు కొంచెం మ్యూట్ చేసుకుంటే బాగుంటుందండి. మాట్లాడేది ఇక్కడ క్లాస్ లో వినపడుతున్నాయి. ఎవరు మాట్లాడుతున్నారు వాళ్ళు లేడీస్. మ్యూట్ చేసుకోమని చెప్పడం విచారకరం. తెలియదు ఆ మాత్రం. అనవసరంగా మాట్లాడుతున్నారు. నిశ్శబ్దంగా ఉండలేని వాళ్ళు నిష్క్రమిస్తే మంచిది అనుకుంటాను సార్. మీకు వస్తున్నాయా సౌండ్స్? వస్తున్నాయి సార్. మాట్లాడకడమ్మా. కాదు, ఇక్కడ ఏమైనా మా ఇంట్లో ఏమో తెలియదు సార్. సరే, కనపడుతుంది కదా? ఏనాక్షర సమామ్నాయమధిగమ్య మహేశ్వరాత్ కృత్స్నం వ్యాకరణం ప్రోక్తం తస్మై పాణినయే నమః. ఏన దౌతా గిరః పుంసాం విమలైః శబ్దవారిభిః తమశ్చాజ్ఞానజం భిన్నం తస్మై పాణినయే నమః. వాక్యకారం వరరుచిం భాష్యకారం పతంజలిం పాణినిం సూత్రకారం చ ప్రణతోస్మి మునిత్రయం. ఓం నమః పాణిని కాత్యాయన పతంజలిభ్యః శబ్ద విద్యా సంప్రదాయ కర్తృభ్యో వంశ ఋషిభ్యో మహద్భ్యో మునిభ్యో గురుభ్యః. పాణిని మహర్షిణ వ్యాకరణ శాస్త్రం లిఖితం ప్రోక్తం, పాణినినా ప్రోక్తం పాణినీయం భవతి. మహేశ్వరాత్తు అక్షర సమామ్నాయం అధిగమ్య కృత్స్నం వ్యాకరణం ప్రోక్తం. తతః ప్రాచీనకాలే కేచన వైదిక భాషాయాः వ్యాకరణం కృతవంతः, కేచన లౌకిక భాషాయాः వ్యాకరణం కృతవంతः. అతः పాణినిః సమస్తస్య వైదిక లౌకిక సంస్కృత వాంగ్మయస్య వ్యాకరణం ఉక్తవాన్. అత ఏవ అత్ర కృత్స్నం ఇతి పదం ప్రయుక్తం. కృత్స్నం వ్యాకరణం ప్రోక్తం తస్మై పాణినయే నమః. పాణినేః అనంతరం వరరుచిః అయమేవ కాత్యాయనః ఇత్యపి ఉచ్యతే. కాత్యాయనేన
वार्तिक ग्रंथः व्यरचि। तदनन्तरं पतंजलि महर्षिणा महाभाष्यं विरचितम्। एवं अष्टाध्यायी सूत्रग्रंथः, अनन्तरं वार्तिकग्रंथः, अनन्तरं महाभाष्यम्। एतत्त्रयं पाणिनीयम् इत्युच्यते। त्रिमुनिव्याकरणम् इति पाणिनिकात्यायन पतंजलीनां मुनित्रयमिति व्यवहारः। अतः मुनित्रयप्रोक्तं व्याकरणं पाणिनीयं त्रिमुनि व्याकरणमिति वदन्ति। तत्र आदौ पाणिनिमहर्षिणा अष्टाध्यायी रचिता। अयं केवलं सूत्रग्रन्थः। तत्र विवरणम्, उदाहरणं, प्रत्युदाहरणम् एतादृशं किमपि न भवति। केवलं संहितारूपेण सूत्राणि सन्ति। तेषां सूत्राणां किंचित काल अनन्तरं मध्ये मध्ये कानिचन परिवर्तनानि कृतानि। अतः वार्तिककारः वररुचिः वार्तिकग्रन्थं लिखितवान्। नाम व्यवहारे वर्तमानायाः भाषायाः निरन्तरं परिणामः भवति। शतसंवत्सर काले भाषायाः परिणतिः बहुविधा दृश्यते। अतः पाणिनिकाले यादृशी भाषा वर्तते तस्याः पाणिनिमहर्षिः व्याकरणं कृतवान्। तदनन्तरकाले काचित् परिणतिः आगता। नाम तत्र तत्र सन्धिविषये वा समासविषये वा इतर विषयेषु वा कश्चन परिणामः जातः। अतः तादृश परिमाणान् सर्वान् अपि स्वीकृत्य तत्र तत्र वररुचिः वार्तिकानि रचितवान्। एतदुभय ग्रन्थं किं तत् पाणिनेय अष्टाध्यायी ग्रन्थं, वररुचि विलिखितं वार्तिक ग्रन्थञ्च पतंजलि महर्षिः व्याख्यातवान्। तदेव महाभाष्यम् इत्युच्यते। बहूनि भाष्यानि सन्ति अस्माकं संस्कृत वाङ्मये। एवं वेदभाष्यं वर्तते, गीताभाष्यं वर्तते, उपनिषद्भाष्यं वर्तते, ब्रह्मसूत्रभाष्यं वर्तते। एवं न्याय मीमांसादि ग्रन्थानामपि भाष्यं वर्तते। परन्तु पतंजलि विरचितस्य भाष्यस्यैव महाभाष्यमिति व्यवहारः। कुत इति चेत् पतंजलिः साक्षात् आदिशेषावतारः। किंच तस्मिन् भाष्ये बहुशास्त्र विषयाः
उक्ताः। अतः सर्वशास्त्रोपकारकत्वेन एतद् भाष्यं पतञ्जलिना निर्मितम् इति हेतोः पतञ्जलिभाष्यस्यैव महाभाष्यमिति व्यवहारः। अतः व्याकरण अध्येतारः आदौ एतेषां मुनीनां पाणिनिकात्यायनपतञ्जलीनां नमस्कारं कृत्वा अनन्तरं व्याकरणाध्ययनं कुर्वन्ति। प्राचीनकाले एतत्त्रयाणां पठनेनैव व्याकरणज्ञानम् आसीत्। एतत्त्रयपठनम् अतीव कष्टतरम् आसीत्। कुत इति चेत् अष्टाध्यायी ग्रन्थे केवलं सूत्राणि दृश्यन्ते। सूत्रस्य समग्रतया अर्थः तत्र ज्ञातुं न शक्यते। अपि च तत्र उदाहरणानि वा प्रत्युदाहरणानि वा न सन्ति। एवं वार्तिकग्रन्थे अपि उदाहरणादिकं न सन्ति। महाभाष्यं प्रतिसूत्रं व्याख्यानरूपम्। अपि च तच्च व्याख्यानम् अतीव विस्तृततया आसीत्। अतः तस्य पठनमपि अतीव कष्टसाध्यम् आसीत्। अतः अस्माकम् अनुजिगृक्षया प्राचीनाः ऋषितुल्याः पंडिताः अष्टाध्यायी वार्तिकं महाभाष्यम् एतद् ग्रन्थत्रयं सम्यक् आलोच्य कौमुदीं निर्मितवन्तः। भट्टोजी दीक्षित महाशयः वैयाकरण सिद्धांत कौमुदी इति ग्रंथं लिखितवान्। अष्टाध्यायी सूत्र क्रमः अपि च अस्मिन् कौमुदी ग्रन्थे सूत्रक्रमश्च भेदतया वर्तते। कुत इति चेत् कौमुदी ग्रन्थः विषयदृष्ट्या विभागेन लिखितः। नाम तत्र सन्धिसूत्राणाम् एकत्र व्याख्यानं, शब्दाधिकारः इति वदन्ति। नाम शब्दानां सप्तविभक्तीनां रूपनिष्पादन विधानम् एकत्र प्रतिपादितम्। अनन्तरमेवमेव सामासिककार्याणाम् एकत्र विषयानुरोधेन प्रकरणविभागः अत्र भवति। अतः जिज्ञासूनाम् अयं ग्रन्थः सुलभतया प्रवेष्टुं योग्यः भवति। अस्माकं दक्षिणदेशे कौमुदी ग्रन्थस्य पाठनम् अधिकतया वर्तते। उत्तरदेशे काशिका ग्रन्थस्य पठनपाठनम् अधिकतया वर्तते। वामनः जयादित्यश्च उभौ अष्टाध्याय्याः काशिका इति नाम्ना व्याख्यानं कृतवन्तौ। तत्र अष्टाध्यायी सूत्रक्रमेण व्याख्यानं भवति। अतः नूतनतया व्याकरण प्रवेशं कर्तुं ये इच्छन्ति तेषां सोऽपि काशिका ग्रन्थः
कष्टतर एव भवति। अतः कौमुदी ग्रंथ अध्ययनेन सुलभतया व्याकरणप्रवेशः अस्माकं भवति इति कृत्वा व्याकरणशास्त्रे आदौ सर्वे अपि कौमुदीं पठन्ति। कौमुदी यदि कंठस्था वृथा भाष्ये परिश्रमः, कौमुदी यदि अकंठस्था वृथा भाष्ये परिश्रमः इति कौमुद्याः प्राशस्त्यम् उच्यते बहुभिः। नाम कौमुद्याः कंठस्थीकरणेन भाष्ये यत् यत् उक्तं तत् सर्वमपि कौमुद्या एव ज्ञायते। अतः कौमुदी ज्ञानानन्तरं भाष्यपठनस्यैव आवश्यकता नास्ति इति प्रशंसारूपेण उक्तिः सा वेदस्य षडङ्गानि सन्ति। भवन्तः सर्वे जानन्ति वा? शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा निरुक्तं व्याकरणं। शब्दः मास्तु। शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति षडङ्गानां नामानि अत्र वर्तन्ते। येषु व्याकरणमतीव प्रधानं। मुखं व्याकरणं प्रोक्तं सर्वविद्यानां व्याकरणमूलकत्वात् इत्युक्तम्। अतः व्याकरणाध्ययनम् अतीव आवश्यकम्। वेद अर्थज्ञानार्थं षडङ्गानां निर्माणं कृतं। तत्र शिक्षा, व्याकरणं, निरुक्तम् एतत्त्रयस्य अतीव उपयोगः अस्ति। इतरेषाम् उपयोगः अस्ति, परन्तु लौकिक वाङ्मये अपि शिक्षा, व्याकरण, निरुक्तानां प्रयोजनम् अतीव वर्तते। तत्रापि व्याकरणस्य प्रयोजनम् अत्यन्तं वर्तते। पाणिनेः पूर्वं बहूनि व्याकरणानि सन्ति स्म। ऐन्द्रं, चान्द्रं, काशकृत्स्नं, कातन्त्रं, शाकटायनं, जैनेन्द्रम्, आपिशलं, सारस्वतम्। एतेषाम् अनन्तरं पाणिनीयव्याकरणम्। इतः पूर्वमेव उक्तवान्, पूर्वे विद्यमानानां व्याकरणानाम् असमग्रतया लिखितत्वात् पाणिनीयस्य समग्रत्वात् पाणिनीयव्याकरण अनन्तरं पूर्वव्याकरणानाम् अध्ययनं नष्टं जातम्। इदानीं ते ग्रन्थाः अपि अस्माकं नोपलभ्यन्ते। पाणिनिः अष्टाध्याय्याः आदौ 14 सूत्राणि विरचितवान्। तेषां वर्णसमाम्नायः इति, प्रत्याहारसूत्राणि इति च व्यवहारः वर्तते। तानि सूत्राणि पाणिनिः महेश्वरात् प्राप्तवान्। अतः आदौ एव एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् इत्युक्तम्। महेश्वरः नृत्यं करोति। तत्र नन्दीश्वरः, महेश्वरस्य
नाट्याय रंगप्रसाधनं नंदीश्वरेण कृतम्। नंदिकेश्वर काशिका इति कश्चन ग्रन्थः वर्तते। अतीव स्वल्पः ग्रन्थः। तत्र अयं श्लोकः दृश्यते। नृत्तावसाने नटराजराजो ननाद ढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। नृत्तावसाने नटराजराजः ननाद ढक्कां नवपञ्चवारम्। नृत्त अनन्तरम् अवसान समये ईश्वरः नटराजराजः ईश्वरः महेश्वरः ढक्कां नव पंच नाम 14 वारं ढक्कां नादितवान्। तत्र ईश्वरमधिकृत्य तपः बहवः मुनयः कुर्वन्ति स्म। तान् सर्वान् उद्धर्तुम् ईश्वरः नवपञ्चवारं ढक्कां नादितवान्। अतएव उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। एतत् शिवसूत्रजालं विमर्शे इति ग्रन्थकर्ता वदति। अहं सूत्रजालस्य 14 सूत्राणां विमर्शनमहं करोमि इति सः उक्तवान्। अनेन श्लोकेन महेश्वरात् पाणिनिः 14 सूत्राणि प्राप्तवान् इति अस्माभिर्ज्ञायते। व्याकरणस्य महाभाष्ये प्रयोजनानि एवमुक्तम्। रक्षोहागमलघ्वसन्देहाः प्रयोजनम्। नाम व्याकरणस्य प्रयोजनं किम् इत्यत्र एतदुक्तं पतञ्जलिना। रक्षा ऊहा आगम लघु असन्देह। वेदानां रक्षणम् आवश्यकम्। अतः कुत इति चेत् व्याकरणज्ञानेन कुत्र सन्धिः भवति, कुत्र आदेशः, कुत्र लोपः, एवं कुत्र उदात्तः, कुत्र अनुदात्तः इत्यादिकं सर्वमपि ज्ञातुं शक्यते। अतः वेदरक्षणार्थं व्याकरणाध्ययनम् अतीव आवश्यकम्। एवं ऊहा। ऊहा नाम अस्माकं वेदप्रतिपादित यज्ञयागादिषु तत्र प्रकृतियागाः केचन विकृतियागाः सन्ति। प्रकृतिवत् विकृतिः कर्तव्या इति वर्तते। प्रकृतियागे यथा क्रियते तद्वत् विकृतियागे अपि कर्तव्यम् इति। तत्र देवतानुरोधेन देवतानाम्नां परिवर्तनम् आवश्यकम्। उदाहरणतया अस्माकं लौकिकव्यवहारे अकारान्तशब्दस्य चतुर्थी विभक्तिः पुंलिङ्गे रामाय इति भवति। इकारान्तशब्दस्य हरिशब्दस्य हरये इति भवति। उकारान्तशब्दस्य गुरवे इति भवति। एवं अरुकारान्तशब्दस्य धात्रे इति भवति। एवं रीत्या तत्तत् शब्दानाम् अनुरोधेन परिवर्तनं भवति। यदा व्याकरणम् अधीतवान् तदा सूर्यादि देवतानां नामसु यत् परिवर्तनं कर्तव्यं तद् अनेन ज्ञायते।
अन्यथा न ज्ञायते। अतः ऊहा नाम तद् ऊहः सूर्याय कश्चन वर्तते, इंद्रदेवता के यज्ञे इंद्राय इति वक्तव्यम्। कुत्रचित् रविः इति भवति, कुत्रचित् कविः इति भवति, रवये इतिवत् कवये इति वक्तव्यम्। एवं रीत्या तत्शब्दानां परिवर्तनं व्याकरणज्ञानेनैव भवति, नो चेत् तथा परिवर्तनं कर्तुं न शक्नोति। किंच आगमः, आगमः नाम धर्मशास्त्रम्। धर्मशास्त्र विधानेन ब्राह्मणेन निष्कारणो धर्म षडंगो वेदो अध्येयो ज्ञेयश्च इत्युक्तम्। षडंगः वेदः अध्येयः इति वदति। अतः वेदाध्ययनेन साकं षडंगानामपि अध्ययनं कर्तव्यम्। अतः तादृश धर्मं वयम् अनुसरामः इति दृष्ट्या अपि व्याकरणाध्ययनं कर्तव्यम् इति भावः। अलघु अलघु इति लघु, लघुना उपायेन भाषाज्ञानार्थं व्याकरणाध्ययनम् आवश्यकम्। इदानीम् अस्माभिः संधि प्रकरणम् एवं समास प्रकरणम् इत्यादिकम् अस्माभिः पठ्यन्ते। तत्र वाङ्मये विद्यमानाः सर्वे समासाः नोच्यन्ते, परन्तु समास प्रकरण अध्ययनेन इतरेषां समासानामपि विज्ञानम् अस्माकं भवति। नाम तत्पुरुषः कथं भवति, अव्ययीभावः कथं भवति, एतादृश विज्ञानम् अस्माभिः लभ्यते तत्समास प्रकरण अध्ययनेन। तद्वारा वाङ्मये विद्यमानानाम् इतरेषामपि ज्ञानं भवति। अतः लघुना उपायेन सुलभतया भाषाज्ञानार्थं व्याकरणाध्ययनम् आवश्यकम्। केवलं भाषाध्ययनाय पदानां वाक्यानां वा अध्ययनेन भाषा संपूर्णतया ज्ञातुं न शक्यते। व्याकरणद्वारा चेत् सुलभतया भाषाज्ञानं लभ्यते। अतः लघु इति प्रयोजनम् उक्तम्। అంటే नाम लघुना उपायेन भाषाज्ञानं लभ्यते यदि व्याकरणाध्ययनम् अस्ति चेत्। अपि च असन्देहः, सन्देहं विना भाषा परिवर्तने वा वाक्य प्रयोगे वा संधि विषये वा समास विषये वा सन्देहं विना भाषा ज्ञानं भवति व्याकरणाध्ययनेन। नाम अयं शब्दः एवं प्रयोक्तव्यः वा एवं प्रयोक्तव्यः वा इति अस्माकं सन्देहः भवति। अथवा सन्धिः अत्र कः सन्धिः आगच्छति, कथं परिवर्तनं भवति इत्यादिकं व्याकरण अध्ययनेन अस्माभिः ज्ञातुं शक्यते। अतः महाभाष्ये पतञ्जलि महर्षिः एवम् उक्तवान्, रक्षोहागम लघ्वसन्देहाः प्रयोजनम् इति। अपि च एकशब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति इत्युक्तम्। एकशब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति। व्याकरणाध्ययनेन किं भवति? साधुशब्दज्ञानं भवति। साधुशब्दज्ञानेन साधुशब्दप्रयोगः भवति। साधुशब्दप्रयोगेन
स्वर्गे लोके कामधुक् भवति इत्युक्तवान्। अतः स्वर्गे लोके सर्वान् कामान् सः प्राप्नोति एतादृश साधुशब्दप्रयोगेण। तत्र केवल साधुशब्दज्ञानं लोकव्यवहारेणापि ज्ञातुं शक्यते, परन्तु शास्त्रपूर्वक साधुशब्दज्ञानेन निस्सन्देहतया भाषाप्रयोगं सः जानाति। अतः शास्त्रान्वितः सुप्रयुक्तः। केवल शास्त्रज्ञानमेव न अलं। कुत इति चेत् कदाचित् शास्त्रज्ञानम् अस्ति तथापि अपप्रयोगं करोति कश्चन। केषाञ्चित् शास्त्रज्ञानं न भवति तथापि लोकव्यवहारेण सह साधुशब्दप्रयोगं करोति। एवम् उभयथा अपि भवति। सत्यपि शास्त्रज्ञाने अपशब्दप्रयोगं करोति कश्चन, शास्त्रज्ञान अभावेपि साधुशब्दप्रयोगं करोति कश्चन। अतः उभयमपि आवश्यकं। शास्त्रज्ञानम् आवश्यकं, साधुशब्दप्रयोगश्च आवश्यकः। अतः व्याकरणाध्ययनम् आवश्यकम् इत्युक्तम्। पाणिनिमहर्षिः अष्टाध्यायी ग्रन्थस्य स्वल्पतया परिचयः, उपरि उपरि यथा कालं परिचयः भवति। अष्टाध्यायी अष्टानाम् अध्यायानां समाहारः अष्टाध्यायी। अत्र प्रत्यध्यायं 4 पादाः भवन्ति। प्रतिपादं कानिचन सूत्राणि। तत्र सूत्राणां संख्याविषये, प्रतिपादं सूत्राणां संख्याविषये नियमः नास्ति। कस्मिंश्चित् पादे अधिकतया भवन्ति, कस्मिंश्चित् पादे न्यूनतया अपि भवन्ति। अतः तत्र संख्यानियमो नास्ति। परन्तु प्रति अध्यायं 4 पादाः भवन्ति। प्रायशः 4,000 सूत्राणि वर्तन्ते। कात्यायनः इतः पूर्वमेव उक्तवान्, वररुचिः इति वदन्ति, वार्तिकग्रन्थं विरचितवान्। अनन्तरं महाभाष्यं, पतञ्जलिमहर्षिः महाभाष्यं लिखितवान्। तत्र सूत्रं कथं वर्तितव्यम् अथवा कथं वा वक्तव्यं, रचना विषये लक्षणानि अत्र उक्तानि। अल्पाक्षरमसन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इति। अल्पाक्षरम् असंदिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यम्। एवं रीत्या सूत्रं भवेत्। नाम दीर्घ सूत्राणि न भवेयुः। यावच्छक्ति अल्पाक्षराणि एव सूत्रे भवेयुः। अल्पाक्षरम् इत्युक्तम् इति कृत्वा सन्देहतया न स्यात्। अतएव अनन्तरमेव उक्तवान् असन्दिग्धं। यावत् शक्यं तावत् अल्पाक्षरं भवेत् सूत्रं। किञ्च तत्र सन्देहः कदापि न भवेत्। कुत इति चेत् शास्त्रं सन्देहतया उच्यते चेत् शास्त्रज्ञानेन प्रयोजनं न भवति। अतः निस्सन्दिग्धतया ज्ञानम् आवश्यकम्।
अतः संदिग्धतया सूत्ररचनं मा भूत्। अपि च सारवत् प्रतिसूत्रं यत्किञ्चित् नूतनं विषयं वदेत्। केवलं नाम पुनरुक्तिः न स्यात् इति तात्पर्यं। सारवत्, सारः नाम वस्तुतः बलम् इत्यर्थः, परन्तु अत्र तत्र पूर्वस्मात् सूत्रात् अनन्तरसूत्रे यत्किञ्चित् नूतनतया वक्तव्यं, पूर्वोक्तमेव पुनः पुनः यत्र कुत्रापि न वक्तव्यम्। अतः प्रतिसूत्रं सारवत् भवेत्, अर्थवत् भवेत्, नूतन अर्थवत् भवेत्, अथवा नूतनार्थ प्रतिपादकं भवेत्। अनञ्च विश्वतोमुखं सूत्रं साधारणतया प्रवर्तनीयं। विश्वतोमुखं नाम बहुषु स्थलेषु यथा प्रवर्तते तथा रचनीयं। कुत इति चेत् प्रतिप्रयोगम् एकम् एकं सूत्रं रचनमिति चेत् कष्टं भवति। अतः एकमेव सूत्रं बहुषु स्थलेषु यथा प्रवर्तनीयं भवति तथा लेखनीयं। तदेव विश्वतोमुखं नाम सामान्याकारेण सूत्ररचना भवेत्। अपि च अस्तोभं नाम सूत्रस्य अर्थविषये यदा कदापि येन केनापि समानमेव अर्थं जानीयात्। नाम एकस्य एकथा अपरस्य अन्यथा तत्र अर्थस्फुरणं न स्यात्। कुत इति चेत् काव्यादिषु तत्र व्यङ्ग्यमर्यादा भवति। व्यङ्ग्यार्थः कश्चित् प्रकारेण स्फुरति, सर्वेषामपि एकाकारेण व्यङ्ग्यार्थः न भवति। व्यङ्ग्यार्थः बालकस्य एकविधतया भवति, यूनाम् अन्यथा भवति, वृद्धस्य अन्यथा भवति। एवं तत्र नायकस्य अभिप्रायः अन्यः, नायिकायाः अभिप्रायः अन्यः भवति, अथवा वक्तुः अभिप्रायः एकः, श्रोतुः अभिप्रायः अन्यः भवति, तटस्थस्य अभिप्रायः अन्यथा भवति। एवं रीत्या तत्र काव्यादिषु सर्वथा एकैव अर्थः इति वक्तुं न शक्नुमः। परन्तु शास्त्रे सर्वेषामपि एक एव अर्थः भवति। तत् बालको वा पण्डितो वा वृद्धः वा पुरुषः वा स्त्री वा एवं रीत्या सर्वेषामपि सूत्रस्य अर्थः एक एव भवति। अतः अस्तोभं नाम तत्र सूत्रार्थविषये चलनं परिवर्तनं न भवति इति तात्पर्यम्। अनवद्यं नाम सूत्रेण यत् प्रतिपादितं तत् बहूनाम् अंगीकारतया भवेत्। नाम प्रयोगारूढमिति तात्पर्यम्। प्रयोगविरुद्धतया सूत्ररचनं न कर्तव्यम्। व्याकरणं किमर्थं? भाषास्वरूपज्ञानार्थं व्याकरणं, न तु नूतनपदानां सृष्ट्यर्थं व्याकरणं विरच्यते। वैयाकरणः नूतनपदानां सृष्टिं न करोति, भाषायां विद्यमानानां पदानां स्वरूपम् आविष्करोति। तदेव व्याकरणस्य मुख्यं कार्यं। संस्कृतव्याकरण अध्ययनेन
संस्कृतभाषायां पदस्वरूपं कथं भवति, वाक्यस्वरूपं कथं भवति, अथवा क्रियापदानां निर्माणं कथं भवति, एवं रीत्या ज्ञायते। अतः प्रयोगारूढानां पदानां व्याख्यानम् अत्र व्याकरणे क्रियते। व्याकरणानुसारेण प्रयोगं न भवति, प्रयोगानुसारेण व्याकरणं भवति। कुत इति चेत् आदौ भाषा अस्ति, तदनन्तरं व्याकरणस्य रचनम् अभूत्। आदौ प्रयोगः अस्ति, तदनन्तरं शास्त्ररचनम् अभूत्। अतः प्रयोगानुसरणं व्याकरणं, न तु व्याकरणानुसारी प्रयोगः। अतः बहूनां शब्दानां प्रयोग आरूढानां संस्कारः कर्तव्यः व्याकरणेन। अतः अनवद्यम् इत्युक्तम्। एवं रीत्या सूत्रस्य लक्षणानि उक्तवान्। अनन्तरं वार्तिकग्रन्थः, तत्रापि वार्तिकस्य निर्वचनं विशेषतया अस्ति। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा मनीषिणः। पाणिनिः अष्टाध्यायीं रचितवान्। तदनन्तरं प्रायशः शतसंवत्सराणाम् अनन्तरम् इति चिन्तयन्तु, वार्तिककारः वार्तिकग्रन्थं रचितवान्। मध्यकाले भाषायां परिणामः जातः। अतः तादृश परिणामान् स्वीकृत्य तत्र तत्र पाणिनिसूत्राणां किञ्चित् तत्र परिवर्तनम् अथवा अधिकतया वचनम् अथवा केषाञ्चित् निराकरणम् एवं रीत्या कृतम्। अतः वार्तिकग्रन्थे त्रयः विधयः भवन्ति। उक्तानां चिन्ता, अनुक्तानां चिन्ता एवं दुरुक्तानां चिन्ता। उक्तानां चिन्ता, तत्र ककारः नष्टः। उक्तानां चिन्ता, अनुक्तानां चिन्ता, दुरुक्तानां चिन्ता। चिन्ता नाम आलोचनम्। उक्तानां विषयाणां चिन्तनं करोति, नाम पाणिनिना यदुक्तं तस्मिन् विषये तत्कालीन प्रयोगानुसारेण चिन्तनं करोति। अपि च केचन प्रयोगाः पाणिनेः दृष्टिपथं न गताः, तेषामपि चिन्तनं करोति, अनुक्तानां चिन्तनम्। एवं दुरुक्तानां नाम पाणिनिः असम्बद्धतया वा असाधुतया वा उक्तवान् इति तात्पर्यं न, परन्तु कालान्तरे भाषायाः परिणतिकारणात् पाणिनेः काले यदुक्तं तद् इदानीन्तने काले कदाचित् दोषः एव स्यात्। अतः दुरुक्तानाम् इत्युक्ते यदा वार्तिककारः वार्तिकानि रचयति तत्काले यादृशप्रयोगाः सन्ति तेषां प्रयोगाणां पाणिनिकालिकप्रयोगाणां च यदि भेदः भवति तत्र
परिणामं करोति। नाम तत्कालीनप्रयोगान् स्वीकृत्य किञ्चित् किञ्चित् सूत्रेषु परिवर्तनं सूचयति। एवं रीत्या उक्त अनुक्त दुरुक्तानां चिन्तनं यत्र क्रियते सः ग्रन्थः वार्तिकग्रन्थः इत्युच्यते। अपि च महाभाष्यं तदतीव विस्तृतं। तत्र पाणिनिसूत्राणां प्रतिपदं चिन्तनं क्रियते। एवं वार्तिककारस्य वार्तिकानामपि चिन्तनं क्रियते। तत्र चर्चा अतीव विशालतया महाभाष्ये भवति। एवं रीत्या पाणिनेः व्याकरणस्य परिधिः अतीव विस्तृततया वर्तते। अस्माभिः इदानीं तत्र आदौ प्रथमसोपानं भट्टोजी दीक्षित विरचितायाः कौमुद्याः अध्ययनं तत्र प्रथमं सोपानं। तदिदानीं एतावत्पर्यन्तं यद्मया प्रेषितं तस्य आवश्यकता नास्ति। भवतां समीपे कौमुदी ग्रन्थः वर्तते वा? आं महोदय। आं महोदय। भवतु भवतु। पश्यन्तु, तत्र आदौ एकः श्लोकः वर्तते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। विरच्यते मया विरच्यते कर्मणि प्रयोगः। वैयाकरणसिद्धान्तकौमुदी, इयं वैयाकरणसिद्धान्तकौमुदी मया विरच्यते। तत्र भट्टोजी दीक्षितमहाशयस्य वचनमेतत्। अतः सः वदति मया इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते इति उच्यते, लिख्यते, प्रतिपाद्यते। एवं रीत्या वक्तव्यम्। किं कृत्वा? तत्र प्रथमपादे उक्तवान् मुनित्रयं नमस्कृत्य। आदौ इतः पूर्वमेव उक्तवान् मुनित्रयं नाम पाणिनि, कात्यायन, पतञ्जलयः। ते त्रयः मुनयः। मुनीनां त्रयं मुनित्रयं, पाणिनि, कात्यायन, पतञ्जलीनां त्रयं मुनित्रयं। नमस्कृत्य आदौ व्याकरणशास्त्रस्य ते गुरवः। अतः तान् नमस्कृत्य तदुक्तिः परिभाव्य च। तदुक्तिः तेषाम् उक्तिः तदुक्तिः नाम पाणिनि, कात्यायन, पतञ्जलीनाम् उक्तिः वचनानि यानि सन्ति तानि परिभाव्य सम्यगालोच्य। तदुक्तिः परिभाव्य च सम्यगालोच्य नाम पाणिनेः अष्टाध्यायी वर्तते। वररुचेः वार्तिकग्रन्थः वर्तते। पतञ्जलेः महाभाष्यं वर्तते। एतेषां त्रयाणां ग्रन्थानां समालोचनेन मया इयं कौमुदी विरच्यते इत्युक्तवान्। वैयाकरणसिद्धान्तकौमुदी, कौमुदी नाम ज्योत्सना, चन्द्रिका।
యథా రాత్రౌ చంద్రికయా పదార్థాన్ స్పష్టతయా ద్రష్టుం శక్నుమః తథా కౌముద్యాః అధ్యయనేన వైయాకరణ సిద్ధాంతాన్ స్పష్టతయా జ్ఞాతుం శక్నుమః. అతః అస్య గ్రంథస్య కౌముదీ इति नाम कृतवान्. वैयाकरण सिद्धांत कौमुदी. व्याकरणे विद्यमानाः वैयाकरणाः, अतः वैयाकरणाः सिद्धान्ताः. अथवा व्याकरणम् अधीते वेदवा इति वैयाकरणः. नाम व्याकरण रचयितारः अत्र उच्यन्ते. नाम पाणिनिकाचार्येण पतञ्जलयः ते वैयाकरणाः. तेन तैः प्रतिपादिते शास्त्रे ये सिद्धान्ताः वर्तन्ते ते वैयाकरण सिद्धान्ताः. नाम व्याकरणशास्त्र सम्बन्धिनः सिद्धान्ताः. तेषां कौमुदी इव कौमुदी. नाम वैयाकरण सिद्धांतानां स्पष्टतया ज्ञापयित्री कौमुदी. नाम कौमुद्यां यथा वस्तूनां स्पष्टता भवति तद्वत् अस्य ग्रन्थस्य पठनेन वैयाकरण सिद्धांतानां स्पष्टता भवति. अतः तदर्थम् इयं कौमुदी मया विरच्यते इत्युक्तवान्. अत्र कश्चन विशेषः अस्ति. तदुक्तिः इत्यत्र तेषाम् उक्तिः तदुक्तिः इति. तच्छब्दः पूर्वपरामर्शकः बुद्धिस्थपरामर्शकः अपि भवति. तद् शब्दः पूर्वपरामर्शकः, पूर्वं यदुक्तं तस्य परामर्शकः. अत्र मुनित्रयं नमस्कृत्य इत्युक्तं पूर्वम्. अतः तच्छब्देन मुनित्रयपरामर्शः भवति. अतः तदुक्तिः मुनित्रयस्य उक्तिः परिभाव्य सम्यगालोच्य इत्युक्तम्. अपि च अन्यः अर्थः वर्तते, बुद्धिस्थपरामर्शकः. तच्छब्देन बुद्धौ यद् वर्तते तस्यापि परामर्शः भवति. अत्र बुद्धिस्थः कः? नाम पाणिनि सिद्धांत व्यतिरेकिनाम् अभिप्रायः. पाणिनि सिद्धांत व्यतिरेकिनाम् अभिप्रायः सः बुद्धिस्थः. ये केचन जनाः तद्व्यतिरेकतया अपि प्रतिपादनं कृतवन्तः. इतः पूर्वं कानिचन व्याकरणानि सन्ति खलु, तेषु व्याकरणेषु पाणिनि व्याकरण अननुसारि विषयाः वर्तन्ते, भिन्नतया केचन विषयाः वर्तन्ते. अतः तेषाम् उक्तिः परिभाव्या. अत्र परिभाव्य शब्दस्य समालोच्य इत्यर्थो न, अन्यः अर्थः वर्तते. परौ भुवो अवज्ञायाम् इति वर्तते. परिपूर्वक भूधातोः तिरस्कारः इत्यर्थः. अतः तेषाम् उक्तिः परिभाव्य च नाम तिरस्कृत्य च इति. नाम पाणिनि सिद्धांत व्यतिरेकिनाम् अभिप्रायान् तिरस्कृत्य पाणिन्यादि मुनित्रय प्रतिपादित सिद्धांतानां स्पष्टतया प्रदर्शिकां कौमुदीं अहं रचयामि इति तात्पर्यम्. ఒక్కసారి ఎంతవరకు సంస్కృతంలో చెప్పాను మీకు. ఎందుకు చెప్పాను అంటే సంస్కృతము యొక్క పరిజ్ఞానము చాలా ఉండాలి. అది మీరు ఎంతవరకు అర్థం చేసుకోగలుగుతున్నారు అనేది మీకు మీరు పరీక్షించుకోవడానికి ఉపయోగిస్తుంది.
అందుకోసము సంస్కృతంలో చెప్పాను, తెలుగులో కూడా చెప్తాను. కానీ కొంతమందికి తెలుగు రాని వాళ్ళు కూడా ఉండొచ్చు ఎవరైనా. అటువంటి వాళ్ళకి సంస్కృతంలో తప్పనిసరిగా చెప్పాల్సిన అవసరం ఉంటుంది. అందుచేత సంస్కృతం తప్పనిసరిగా చెప్పాలి ఒకటి. మరొకటి, ముందు వ్యాకరణ శాస్త్రం సంబంధించి మనం దాని గురించి ఏం రాయాలన్నా సంస్కృతంలో రాయాలి. సంస్కృతంలో రాయాలి అంటే శాస్త్ర విషయాన్ని రాసేటప్పుడు ఎలా రాస్తారు అనేటువంటిది కూడా మనకి తెలియాలి. అందుకోసం కూడా సంస్కృతంలో చెప్పినట్లయితే ఎలా రాయాలో కూడా తెలుస్తుంది. అందుచేత సంస్కృతంలో చెప్పడం అవసరమని చెప్పడం జరిగింది. మీరందరూ యథాశక్తి అర్థం చేసుకోవడానికి ప్రయత్నించండి. ఏదైనా సందేహం వస్తే ఈ పైన ఏదైనా ఒక క్లాస్ ఏం చేస్తున్నామంటే కొన్ని క్లాసులు అయిన తర్వాత మీ సందేహాలు తీర్చుకోవడానికి ప్రత్యేకం ఒక క్లాసు పెట్టుకుని దాంట్లో ఎవరెవరికి ఎటువంటి సందేహాలు ఉన్నాయో ఆ సందేహాలు తీర్చే ప్రయత్నం చేస్తాను. వీలైనంత వరకు సంస్కృతంలో చెబుతూ మీకు తెలియదేమో అనిపిస్తే అక్కడక్కడ మళ్ళీ తెలుగులో కూడా చెప్తూ ఉంటాను. ఈ మునిత్రయం నమస్కృత్య అనేటువంటి దానికి ఏమిటంటే, పాణిని కాత్యాయన పతంజలుడి యొక్క వారికి నమస్కారం చేసి వారి యొక్క మాటలను, అంటే వాళ్ళు చెప్పినటువంటి గ్రంథాలు ఉన్నాయి కదా, వాటిని బాగా ఆలోచించి ఈ వైయాకరణ సిద్ధాంత కౌముదిని నేను రాస్తున్నాను అని చెప్పాడు. అంతేకాకుండా ఈ పాణిని వ్యాకరణానికి విరుద్ధములైనటువంటి అభిప్రాయాలు కూడా కొంతమంది కలిగి ఉన్నటువంటి వాళ్ళు ఉన్నారు. ఎందుకంటే ఇదే కొత్త వ్యాకరణం కాదు కదా, ఇంతకుముందు 7 వ్యాకరణాలు ఉన్నాయి. పాణిని వ్యాకరణం 9వ వ్యాకరణం అని అంటారు. అందుచేత అంతకు పూర్వులు చెప్పినటువంటివి పాణిని చెప్పిన దానికి విరుద్ధంగా కూడా ఉండొచ్చు. అటువంటి వాటిని నేను తిరస్కరించి పాణిని ఈ మునిత్రయము చెప్పినటువంటి సిద్ధాంతాల్ని దీంట్లో స్పష్టంగా చెబుతున్నాను. ఆ ఉద్దేశంతో ఈ గ్రంథాన్ని రాస్తున్నాను అనే అభిప్రాయం కూడా ఉందన్నమాట. అంచేతే తదుక్తి పరిభావ్యచ అంటే తచ్చబ్దము పూర్వ పరామర్శకము, బుద్ధిస్థ పరామర్శకము అని అంటారు. అంటే ఇప్పుడు లోక వ్యవహారంలో చూడండి, ఎవరితోటైనా మాట్లాడేటప్పుడు నీకు ఈ విషయం తెలుసా, అయితే అగో వాడు ఇలా అన్నాడు నీకు తెలుసా అంటాడు. ఈ వాడనేది చెప్పేవాడికి తెలుసు కానీ వినేవాడికి తెలియదు. కానీ మనం ప్రారంభిస్తూనే వాడు ఇలా అంటున్నాడు, అయితే అది ఇలా ఉన్నది, అయితే ఈ విషయం తెలుసా అని వాడేస్తున్నాం. సర్వనామ శబ్దం, నామవాచకం తెలిస్తే కదా సర్వనామం తెలిసేది. ఆ విషయం తెలియకుండానే ఎదుటి వాటితో ఇలా మాట్లాడుతున్నాం. ఎందుకు అలా మాట్లాడుతున్నామంటే మన బుద్ధిలో వాడెవడో మనకు తెలుసు. కాబట్టి బుద్ధిస్థ పరామర్శకము తచ్చబ్దము అని కూడా అన్నారు. ఇక్కడ పూర్వపరామర్శకముగా మునిత్రయాన్ని స్వీకరించినప్పుడు మునిత్రయము యొక్క మాటలను బాగా ఆలోచించి అని అర్థం. బుద్ధిస్థ పరామర్శకముగా స్వీకరించినప్పుడు పాణిని సిద్ధాంతాలకి వ్యతిరేకముగా ఎవరైనా ఉన్నటువంటి వాడు ఉన్నారు కాబట్టి వాళ్ళ యొక్క మాటల్ని నేను తిరస్కరించి ఈ వైయాకరణ సిద్ధాంత కౌముదిని రాస్తున్నాను అని ఈయన యొక్క అభిప్రాయము. దీని తర్వాత మాహేశ్వర సూత్రములు అంటారు. ఆ 14 సూత్రములు ఒక్కసారి ఆ సూత్రములు చదివి ఈరోజు ముగిస్తాను. రేపు ద్వితీయ విగ్రహం కాకుండా రేపు కూడా పాఠము చెబుతాను. ఆ సూత్రాలు చెప్తాను. ఒకసారి మీరు మీ దగ్గర పుస్తకం ఉంటే చూడండి. ఐఉన్ రులుక్ ఏవోన్ ఐఔచ్ హయవరట్ అల్లన్ యామాగాణానం జభై గడధష్ జబగడదష్ ఖాఫా ఛఠ చటతౌ కపై శశసర్ హల్ అని ఇవి 14 సూత్రాలు. ఇది మాహేశ్వరాణి సూత్రాణి, ఇవి మహేశ్వరాత్ ఆగతాని మాహేశ్వరాణి, మహేశ్వరం నుండి వచ్చినవి. ఇందాక చెప్పుకున్నాం కదా, వృత్తావసానే నటరాజరాజు అని. అంచేత ఆయన 14 సార్లు డక్క మోగిస్తే ఈయనకి ఈ సూత్రాలలాగా వినిపించింది. అంటే డక్క నుంచి వర్ణాలు రావు కదా, అనుకరణ శబ్దం అంటాం. అనుకరణ శబ్దాలంటే ఇప్పుడు చెట్టు పెడపెడలాడుతూ జంతికలు కరకరలాడుతూ అని అంటాం. కరా కరా అని జంతికలు ఏమనవు, మన నోట్లోంచి కూడా కరా కరా అని రాదు, కానీ ఆ వినబడేటప్పుడు అటువంటి ధ్వని వస్తుంది. వాటికి అనుకరణ శబ్దములు అని పేరు. అలాగే
ఆ డక్క 14 సార్లు మోగినప్పుడు పాణిని మహర్షికి ఈ విధంగా వినపడ్డాయి. అందుచేత అంటే ఆయన వ్యాకరణం రాయాలనుకుంటున్నాడు కాబట్టి ఆయనకు ఆ విధంగా వినపడ్డాయి. ఇంకొక ఆయనకి సంగీత విద్వాంసులు సనకాది సిద్ధులు ఉన్నారు, వాళ్ళకి మరో రకంగా వినపడ్డాయి. అంటే ఎవరు దేన్ని కోరుకున్నారో ఆ విధంగా అనుకరణ శబ్దాలు అలాగే ఉంటాయి. ఇప్పుడు చూడండి, కొంతమంది కాకి కావు కావు అంటోంది అంటారు, కోకిల కూ కూ అంటోంది అంటారు, కోడి కుక్కరోకో అంటోంది అంటారు. అవన్నీ కూడా అనుకరణ శబ్దాలే, మనం ఎలా భావిస్తే అలాగే అన్నట్టు అనిపిస్తుంది అనమాట. అలాగా పాణినికి ఆ మహేశ్వరుడు నుండి ఈ 14 సూత్రాలు వచ్చాయి కాబట్టి వీటికి మాహేశ్వర సూత్రములు అని పేరు. మాహేశ్వరాణి సూత్రాణి అనాది సంజ్ఞార్థాని. ఈ సూత్రములు ఆయన ఇక్కడ ఎందుకు చెప్పారు? కేవలము సంస్కృత భాషలో ఉన్న అక్షరాలు చెప్పడం కోసం చెప్పలేదు. అయితే వర్ణములన్నిటినీ చెప్పారు కాబట్టి దీనికి వర్ణ సమామ్నాయము అనే పేరు కూడా ఉన్నది. ఉన్నప్పటికీ పాణిని యొక్క ఉద్దేశ్యం ఏమిటి? ఈ సూత్రాలు ఇక్కడ చెప్పడం, ఇలా చెప్పడానికి ఉద్దేశం అనాది సంజ్ఞార్థాని. అన్, అక్, అచ్, హల్, యన్ ఇత్యాది సంజ్ఞలు ఎదురు మనకు వస్తాయి. ఆ సంజ్ఞలు కోసం అని చెప్పి ఈ సూత్రములు ఇలా నిర్మింపబడ్డాయి. అంచేతనే మనం సాధారణంగా చదువుకునేటువంటి అక్షరాల యొక్క క్రమంలో ఇక్కడ ఉండవు. పాణిని తాను రాయబోయేటువంటి శాస్త్రానికి ఏ క్రమం అవసరమో దాన్ని దృష్టిలో పెట్టుకుని ఈ సూత్రాలు ఆయన ఇక్కడ ఇచ్చారు. కాబట్టి కేవలము వర్ణ సమామ్నాయం కాదు, ఇది అనాది సంజ్ఞల కోసమై ఈ విధంగా నిర్మింపబడినటువంటి సూత్రాలు అన్నమాట ఇవి. సరే, ఇక్కడితోటి ఆపుతున్నాను. రేపు మళ్ళీ ఇదే సమయానికి కలుద్దాము. స్వస్తి.